हरिः ओम्। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुञ्च प्रणमामि पुनः पुनः। उपस्थिताः समेपि आचार्याः श्रोतारः छात्राः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुमहं भवतां समेषां पुरतः उपस्थितोऽस्मि। तत्र यथा भवन्तः जानन्ति अहं च स्मरामि यद् अद्य 8सप्ततिः संख्यात्मिका या कारिका विद्यते, तस्याः अथ च 79 या कारिका वर्तते, तस्याश्च व्याख्यानं कर्तव्यं वर्तते। तत्र इतः पूर्वं प्राकृतध्वनेः किं कार्यं, वैकृतध्वनेः किं कार्यं, अथ च प्राकृतध्वनेः स्वरूपं किमस्ति, वैकृतध्वनेः स्वरूपं किमस्ति इति प्रतिपादितं वर्तते। इदानीं ध्वनिस्फोटयोर्मध्ये ध्वनिः स्फोटस्य भेदकः नास्ति। ध्वनिः स्फोटस्य भेदकः नास्ति इति ध्वनिनिष्ठः यः कालः सः कालोपि स्फोटकालभेदकः नास्ति इति प्रतिपादयितुं स्वसिद्धान्तम् उपस्थापयितुम् एव इदं पद्यं लिखति आचार्यः यद् शब्दस्य ऊर्ध्वमभिव्यक्तेः वृत्तिभेदे तु वैकृताः ध्वनयः समुपोहन्ते स्फोटात्मा तैः न भिद्यते। अन्वयः अस्य पद्यस्य इत्थमस्ति यद् शब्दस्य अभिव्यक्तेः ऊर्ध्वं, शब्दस्य अभिव्यक्तेः ऊर्ध्वं वृत्तिभेदे तु वैकृताः ध्वनयः समुपोहन्ते तैः स्फोटात्मा न भिद्यते। शब्दार्थः विद्यते शब्दस्य कीदृशः सः शब्दः वर्तते, तो यह शब्दः आन्तरः नित्यः स्फोटाख्यः यः शब्दः। शब्दपदेनत्र आन्तरः शब्दः, आन्तरः नित्यः स्फोटाख्यः यः शब्दः, तस्य शब्दस्य अभिव्यक्तेः ऊर्ध्वम्, ऊर्ध्वम् अर्थात पश्चात, अनंतर। तो यह शब्दः आन्तरः नित्यः स्फोटाख्यः तस्य शब्दस्य अभिव्यक्तेः, अभिव्यक्तेः तो यथा पूर्वमागतं यद् अभिव्यक्तिः आन्तरः, आन्तरस्य स्फोटाख्यस्य नित्यस्य शब्दस्य अभिव्यक्तिः प्राकृतध्वनिना भवति। अतः अभिव्यक्तेः प्राकृतध्वनिना अभिव्यक्ति अनन्तरम्, ऊर्ध्वमर्थात् अनन्तरं, प्राकृतध्वनिना अभिव्यक्ति अनन्तरं वृत्तिभेदे, वृत्तिपदेनत्र द्रुता मध्यमा विलंबिता च या वृत्तिः, तो वृत्तिभेदे हेतवः नित्यस्य शब्दस्य स्फोटाख्यस्य आन्तरस्य अभिव्यक्ति ध्वनेः अभिव्यक्त्यानन्तरं द्रुतादिवृत्तिभेदः हेतुः भवति, न तु कालभेदे हेतुः। द्रुतादयः ये वृत्तिभेदाः सन्ति, ते द्रुतादयः वृत्तिभेदाः द्रुतादिभेदे हेतवः एव भवन्ति। प्राकृतध्वनिः
न तो स्फोटस्य स्फोटनिष्ठ कालभेदस्य हेतुः भवति। वैकृताः ध्वनयः या वैकृतो ध्वनिः द्रुतादिवृत्तिभेदे एव हेतुः, अथ च वैकृतध्वनिः समुपोहन्ते अर्थात अविच्छेदेन अनुवर्तमानः समूह रूपतां प्राप्नोति, न तो तैः ध्वनिभिः स्फोटस्य यत् स्वरूपं तत्स्वरूपं न भिद्यते। अर्थात ध्वनिनिष्ठः यः धर्मः तादरूप्यस्य अनतिदेशात् तादरूप्यस्य अतिदेशः स्फोटे न भवति। यदि ध्वनिवृत्ति तादरूप्यस्य अतिदेशः स्यात् तदा तु कालभेदः स्यात्। यतो हि कालभेदः अपि ध्वनौ एव वर्तते। अर्थात अखंडतायाः नित्यतायाः एकत्वस्य च प्रतिबंधकाः यावन्तोऽपि धर्माः ते समेऽपि धर्माः ध्वनिनिष्ठाः एव भवन्ति। ध्वनिनिष्ठाः ये धर्माः तेषु धर्मेषु एकस्यापि धर्मस्य स्फोटाख्ये शब्दे नातिदिश्यते नारोप्यते। अतः स्फोटः एकः स्फोटाख्यः शब्दः एकः अखंडः शुद्धः इति। अथवा इदमपि प्रश्नरूपेण वक्तुं शक्यते यद् यथा स्फोटे वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिः। वर्णस्य ग्रहणे हेतुः यथा प्राकृतो ध्वनिः विद्यते तथा वृत्तिभेदे हेतुः वैकृतो ध्वनिः विद्यते। स्फोटे वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिः यथा भवति तथा वृत्तिभेदे हेतुः वैकृतो ध्वनिः भवति। एवं सति एवंच स्फोटे प्राकृतध्वनेः ह्रस्वादिकालभेदवत् वैकृतध्वनेः वृत्तिकालभेदः किं न स्यात्, कथं न स्यात्। यदि प्राकृतध्वनेः स्फोटस्य अभिव्यक्ति स्फोटाख्यस्य शब्दस्य अभिव्यक्तिः लाभः ज्ञानम् येन ध्वनिना भवति तद ध्वनिनिष्ठः यः धर्मः एकमात्रिकः द्विमात्रिकः त्रिमात्रिकश्च ह्रस्व दीर्घ प्लुतादयः यथा तेषां धर्माणां तत्र कालभेदः भवति। एकमात्रिकः कालः भिन्नः, द्विमात्रिकः कालः भिन्नः, त्रिमात्रिकः कालः भिन्नः इति। तदवत् वैकृतो यः ध्वनिः विद्यते, वैकृत नामकः यः ध्वनिः विद्यते सः ध्वनिस्तु कालभेदे सः ध्वनिः कालभेदकः कथं न भवति इति शंकां परिहरनेव प्राकृतवैकृतयोः वैषम्यं दर्शयितुम् इदं पद्यमुक्तवान्। शब्दस्य ऊर्ध्वम् अभिव्यक्तेः वृत्तिभेदे तु वैकृताः। तात्पर्यमिदमस्ति यद् प्राकृतध्वनिना स्फोटस्य अभिव्यक्तेः पश्चात् प्राकृतध्वनिना
स्फोटस्य अभिव्यक्तेः पश्चात् अनुवर्तमानः वैकृतः ध्वनिः वृत्तिभेदे द्रुतमध्यम विलंबितादि वृत्ति या द्रुतादि वृत्ति भेदे हेतु सन्नपि स्फोट व्यतिरेकेण उपलभ्यमानः तद्रूपस्य आरोपः न भवति। स्फोटे ह्रस्वादि काल भेदवत् वृत्ति काल भेद व्यवहारं न भवतीति। प्राकृति ध्वनि निष्ठः यः धर्मः ह्रस्वादि व्यवहारः सह व्यवहारः यथा स्फोटे भवति तदा वैकृत ध्वनि निष्ठः यः वृत्तिभेदः मध्यमादिवृत्तिभेदः सह व्यवहारः स्फोटे तस्य आरोपः स्फोटे न भवति। अर्थात वैकृतध्वनिनिष्ठः यः व्यवहारः वैकृतध्वनिनिष्ठः यः धर्मः तस्य धर्मस्य आरोपः स्फोटे भवति, किन्तु वैकृतध्वनिनिष्ठस्य धर्मस्य आरोपः स्फोटे न भवति। यथा अंधकारे स्थितः यः घटः विद्यते तस्य घटस्य प्रदीपादि प्रकाशे ज्ञानं भवति, किन्तु अंधकारे स्थितः अंधकारे विद्यमानः यः घटः सः घटः पूर्वतः एव विद्यते। प्रदीप प्रकाशाद पूर्वमेव विद्यते, तो पूर्वतः अंधकारे विद्यमानः यः घटः तस्य घटस्य ज्ञानं प्रदीपादि प्रकाशेन जायते। तो प्रदीपादि प्रकाशः जायमानः तमसि स्थितः तमसि विद्यमानः यः घटः तत्र प्रथमं घटादि स्वरूप ज्ञानं भवति। प्रकाशः प्रथमं घटादि स्वरूप ज्ञाने कारणं भवति। एवं सति घटस्य प्रथम स्वरूपादि ज्ञानानन्तरं घटस्य प्रथम स्वरूपादि ज्ञाते सति तदुत्तर कालम अनुवर्तमानः यः प्रकाशः यावत् कालं सः प्रकाशः तिष्ठति तावत् कालं प्रकाशेन जायमानः यः घटः तस्य घटस्य ज्ञान संतान रूपायाः वृत्तेः एव हेतुः भवति। तमसि विद्यमानः यः घटः तस्य घटस्य ज्ञानं प्रदीपादि प्रकाशेन जायते। प्रदीपादि प्रकाशेन जायमानः यः घटः तस्य घटस्य ज्ञानस्य सत्ता ज्ञान संतान रूपा वृत्तिः ज्ञान संतान रूपा सत्ता तावदेव प्रतीयते यावद तत्र प्रदीपस्य यावद तत्र दीपकस्य प्रकाशः विद्यते। दीपकस्य प्रकाश समाप्त्यनन्तरं पुनः घटस्य अंधकार कारणात् तम कारणात् प्रत्यक्षात्मकं ज्ञानं न भवति। तद्वदेव प्राकृतः यः ध्वनिः विद्यते तेन ध्वनिना स्वरूपेण अज्ञातः स्वरूपतः अज्ञातः यः स्फोटाख्यः शब्दः तस्य अभिव्यक्तिः भवति
तस्य अभिव्यक्ति कारणात् प्राथमिक स्वरूपस्यैव ज्ञाने कारणं भवति प्राकृतो ध्वनिः। स्फोटस्य प्राथमिक स्वरूप ज्ञाने हेतुः भवति प्राकृतो ध्वनिः। तदनन्तरं येन रूपेण सः स्फोटः अभिव्यक्तः तस्य व्यक्तस्य स्फोटस्य पश्चात् अनुवर्तमानः यः वैकृतः ध्वनिः तत्र तेन ध्वनिना स्फोट विषयः समुपजात या बुद्धिः सा अविच्छेदेन प्रवर्तयति अग्रे सारयति, न तु वैकृत ध्वनिनिष्ठस्य कस्यचिदपि धर्मस्य द्रुतादिवृत्तिभेदस्य आरोपः भवति, व्यवहारो वा भवति। तात्पर्यमिदमेव विद्यते यद् अंधकार कारणात् अज्ञातः यः घटः तस्य घटस्य दीपक प्रकाशात् ज्ञाने जाते तस्य घटस्य तावदेव ज्ञानं भवति तावदेव प्रत्यक्षात्मकं ज्ञानं जायते तस्य स्वरूपस्य वा यावद् तत्र दीपक प्रकाशः वरीवर्ति। यदा दीपक प्रकाशः न्यूनः अथवा निर्वापः भवति दीपकस्य प्रकाशः समाप्तः भवति यदा तदा यस्य घटस्य प्राथमिक स्वरूपस्य ज्ञानं जातमपि तस्य पुनः ज्ञानं न भवति, प्रत्यक्षात्मकं ज्ञानं तस्य न भवति। तादृशी एव स्थितिः विद्यते यद् प्राकृतध्वनिना सर्वप्रथमं प्राकृतध्वनिना स्फोटाख्यस्य शब्दस्य प्राथमिक स्वरूपस्य ज्ञानं प्राथमिक स्वरूपेण ज्ञातः यः स्फोटः तस्य स्फोटस्य ज्ञानं सत्तायाः विस्तारो वा तावदेव भवति यावद् वैकृतो ध्वनिः तस्य सत्तायाः विस्तारं करोति चिरकालं यावत् तस्य सत्तां स्थापयति वैकृतो ध्वनिः। इदमेव कार्यं वर्तते प्राकृतध्वनेः वैकृतध्वनेश्च। तत्र प्राकृतध्वनिनिष्ठस्य ह्रस्वादि मात्रस्य एकमात्रिकस्य द्विमात्रिकस्य त्रिमात्रिकस्य वा या त्रिमात्रिकत्वरूपा यः धर्मः तद्धर्मवान् स्फोटः भवति अर्थात आरोपः भवति। अतः स्फोटेपि एकमात्रिकत्व द्विमात्रिकत्वादि व्यवहारः जायते, किन्तु वैकृतध्वनिनिष्ठः यः द्रुतादिवृत्तिभेदः द्रुतादिवृत्तिरूपः धर्मः वैकृतिध्वनिनिष्ठः तस्य धर्मस्य आरोपः न भवति। स्फोटे अभिव्यक्ते स्फोटे इदमेव तात्पर्यं प्रतिपादितवान् आचार्यः भर्तृहरिरिति। इदानीम् अग्रिमं पद्यं विद्यते यद् इन्द्रियस्यैव संस्कारः शब्दस्यैव उभयस्य वा क्रियते ध्वनिभिः वादाः
त्रयो अभिव्यक्तिवादिनाम् अत्र मतत्रयम् संस्कारः कस्य कर्तव्यः तत्र पूर्वं संस्कारो नाम किम् अत्र संस्कार पदेन कस्य ग्रहणं भवति इति अवश्यमेव विवेचनीयमस्ति। अनन्तरमेव अस्य अनेन पद्येन किं प्रतिपादयितुम् इच्छति इत्यस्य ज्ञानं भविष्यति। तत्र संस्कारः भवति अपूर्वशक्तीनाम् आधानम् अर्थात यस्य जनस्य श्रोत्रेन्द्रियं स्वशब्दग्रहणे असमर्थो भवति। यस्य श्रोत्रेन्द्रियं शब्दग्रहणे असमर्थो भवति तत्र असमर्थभूतं यत् श्रोत्रेन्द्रियं तस्मिन् श्रोत्रेन्द्रिये अपूर्वशक्तेः आधानमेव संस्कारः अर्थात श्रवणशक्तेः शक्तिः किं भवति सामर्थ्योपपादनम्। तो या शक्तिः नासीत् श्रवणेन्द्रिये तस्याः शक्तेः समुत्पादनं भवति। समुत्पादनमेव संस्कारः। श्रोत्रेन्द्रियस्य यत् कार्यमस्ति श्रोत्रेन्द्रियस्य कार्यमस्ति शब्दग्रहणरूपं। तो श्रोत्रेन्द्रियस्य यत् कार्यं तस्मिन् कार्ये असमर्थावस्थायां सामर्थ्योत्पादनमेव तस्य संस्कारः। अन्यत्र संस्कार अन्यत् किमपि नास्ति। श्रोत्रेन्द्रियस्य यत् कार्यं निर्धारितं निश्चितं पूर्वतः एव अनादिकालतः एव श्रोत्रेन्द्रियस्य यत् कार्यं निर्धारितं वर्तते शब्दस्य ग्रहणरूपं कार्यं। यदि शब्दग्रहणरूप कार्यकरणे श्रोत्रेन्द्रियस्य सामर्थ्यं न भवति चेत तद विनष्टस्य सामर्थ्यस्य अथवा आसीदेव नहि पूर्वतः यत् सामर्थ्यं तत् अपूर्व सामर्थ्योत्पादनमेव भवति संस्कारः। अथ च संस्कारपदेन द्वितीयमिदं कारणमस्ति। यथा रसः प्रसुप्त संस्कार विशेषः भवति। रसः किं भवति? प्रसुप्त संस्कार विशेषः। प्रसुप्त संस्कार विशेषस्य रसस्य उद्भावः भवति। कारणं किमपि स्यात्। अस्थायी भावः रसस्मृतः। तत्र संस्कार विशेषः यः रसः प्रसुप्त संस्कार विशेषः यः रसः तत्र प्रसुप्तः यः संस्कारः तत्र संस्कारस्य उत्पादनं न भवति। तत्र रसस्य उत्पादनं न भवति। रसः न केनचित् उत्पाद्यते। रसः ब्रह्मस्वरूप रसस्य यत् स्वरूपं तदेव स्वरूपं ब्रह्मणः विद्यते।
अतः रसः नोत्पादनीयः, उत्पादनीयं वस्तु न विद्यते रसः। किंतु प्रसुप्त तद्विषयकः प्रसुप्तः यः संस्कारः प्रसुप्तः अस्ति, तस्य प्रसुप्तस्य संस्कारस्य जागृतिः भवति, उद्भावनं भवति, जागरणं भवति तस्य प्रसुप्तस्य संस्कारस्य। एवमेव शक्तिः विद्यते, किंतु विद्यमानापि शक्तिः प्रसुप्ता जाता। विद्यमानापि शक्तिः किं प्रसुप्ता जाता। प्रसुप्तायाः शक्तेः पुनः समुत्पादनमेव संस्कारः। चिन्तयन्तु, इंद्रियमपि सम्यक् अस्ति, विषयोपि सम्यक् विद्यते, किंतु विषयेन्द्रिययोः यदि सान्निध्यं नास्ति चेत् तदा किं तेन इंद्रियेण तस्य विषयस्य ज्ञानं भवति, ज्ञानं भवितुं शक्नोति। भवतु इंद्रियम् अतीव सम्यक्, अथ च विषयः सम्यक् भवतु, किंतु यावत् विषयेन्द्रिययोः सान्निध्यं न भवति परस्परं, तावद् तेन इंद्रियेण तस्य विषयस्य ज्ञानं न भवति। तृतीयः संस्कारः अयमेव। इदानीम् अन्वयं वदामि पद्यस्य। यद् अथ च शब्दस्य ऊर्ध्वमभिव्यक्तेः इति पूर्वम् इत्याकारकं यत् पूर्वं पद्यं विद्यते, तेन पद्येन शब्दः नित्यः शब्दस्य अभिव्यक्तिवादं स्वीकृत्य तस्य शब्दस्य व्यञ्जकः भवति ध्वनिः इत्यपि प्रतिपादितमेव। व्यञ्जकत्वं वस्तुतः किं भवति, व्यञ्जकता कुत्र भवति? व्यञ्जकः सः एव भवति यः आवरणस्य भङ्गं करोति। आवरण भङ्गत्वमेव व्यञ्जकत्वम्, अन्यत् किमपि व्यञ्जकत्वं नास्ति। व्यञ्जकस्य कार्यं किमस्ति, व्यञ्जकत्वेन विवक्षितस्य किं कार्यं, व्यञ्जकत्वेन विवक्षितस्य कार्यमिदमेव भवति यदावरणं तस्य आवरणस्य भङ्गः भवति, नाशः भवति। अथ च संस्कार विशेषेण आवरण भंग रूप संस्कार विशेषेण पूर्वतः सिद्धवस्तुनः ज्ञानजनकत्वमेव व्यञ्जकत्वम्। एवं सति येन संस्कार विशेषेण पूर्वतः सिद्धवस्तुनः ज्ञानजनकत्वं व्यञ्जकत्वे वर्तते, स च संस्कारः कस्य कर्तव्यः? ज्ञान साधन इंद्रियस्य संस्कारः कर्तव्यः, ज्ञान विषयस्य संस्कारः कर्तव्यः, अथवा विषय इंद्रिय द्वयोः संस्कारः कर्तव्यः? तत्र संस्कारः कः अस्ति इत्यपि मया प्रतिपादितं। यद् यस्मिन् यस्य इन्द्रियस्य यत् कार्यं तत् कार्यं न करोति, यत् कार्यं न भवति चेत् तदिन्द्रियेण
तदा तस्मिन् इंद्रिये तत्कार्यकरण सामर्थ्योत्पादनमेव इंद्रियस्य संस्कारः। अथवा प्रसुप्तायाः शक्तेः समुद्भावनमेव संस्कारः, अथवा विषयेन्द्रिययोः सानिध्यम विषयेन्द्रिययोः सानिध्यमेव संस्कारः। सामर्थ्योत्पादनम अपूर्वशक्तेः आधानम, अपूर्वायाः शक्तेः आधानम प्रसुप्तायाः शक्तेः समुद्भावनम अथवा विषयेन्द्रिययोः सानिध्यमिति। इति संस्कारोऽपि त्रिविधः अत्र भवति। तत्र पुनः पुनः कथयामि यद् शक्ति अत्र कारिकायां या ब्रह्मकाण्डे अनेकासु कारिकासु शक्तिशब्दः आगतः। तत्र शक्तिः नियतकार्योत्पादन सामर्थ्यमेव भवति। शक्तिपदेन लौकिक कार्योत्पादन सामर्थ्यं शक्तिः। यस्यां नियतकार्योत्पादन सामर्थ्यं विद्यते सा लौकिकी शक्तिः। अनियत कार्योत्पादनं सामर्थ्यं विलक्षणं कार्योत्पादनं सामर्थ्यं यस्यां विद्यते सा अलौकिकी शक्ति। किंतु कार्योत्पादन सामर्थ्यमेव शक्तिः। तच्च कार्यं नियत स्यात् अनियत वा स्यात्, किंतु कार्योत्पादन सामर्थ्यम्। अतः विषये प्रसुप्तायाः शक्तेः समुत्पादनं स्यात्, जागरणं स्यात्, अपूर्वस्य शक्तेः आधानं स्यात्, अथवा विषयेन्द्रियोः सानिध्यं स्यात्। तत्र ध्वनिभिः इन्द्रियस्यैव संस्कारः क्रियते इत्येकः पक्षः। शब्दस्यैव संस्कारः क्रियते इति द्वितीयः पक्षः। यतोहि ध्वनिः व्यञ्जकः स्फोटः व्यङ्ग्यः। एवं रीत्या व्यञ्जकत्वं ध्वनौ व्यङ्ग्यत्वं च स्फोटे। एवं सति ध्वनिना कस्य संस्कारः भवति? तत्र एकं मतं यद् ध्वनिना इन्द्रियस्य संस्कारः भवति। द्वितीयं मतमस्ति यद् ध्वनिना शब्दस्य संस्कारः भवति। तृतीयं मतमस्ति यद् ध्वनिना न हि मात्र इन्द्रियस्य न हि वा मात्र शब्दस्य, किन्तु इंद्रिय शब्दयोः ज्ञानसाधन इंद्रिय शब्दयोः अर्थात विषय इंद्रिय विषययोः उभयोः संस्कारः ध्वनिना भवतीति तृतीयः वादः इति शब्दार्थः अस्य पद्यस्य। इंद्रियस्यैव संस्कारः शब्दस्य द्वितीयः उभयस्य वा तृतीयः वादः क्रियते। केन क्रियते? तो ध्वनिभिः वादाः त्रयः अभिव्यक्तिवादिनां वैयाकरणानां मतत्रयमेव। यतोहि अभिव्यक्तिवादिनः वैयाकरणाः एव सन्ति। नैयायिकाः जन्यतावादिनः सन्ति, शब्दः जन्यः भवति। एवं सति अभिव्यक्तिवादिनां वैयाकरणानां मतत्रयं यद् इन्द्रियस्य संस्कारः, ध्वनिना इन्द्रियस्य संस्कारः, अथवा ध्वनिना शब्दस्य संस्कारः,
अथवा शब्देन्द्रिययोः उभयोः ध्वनिना संस्कारः भवति इति। तत्र इति मतत्रयम् आगतं, किन्तु पद्यस्य तात्पर्यमिदं वर्तते यद् स्फोटः नित्यः। नित्यः स्फोटः, नित्यस्य स्फोटस्य अधिकरणं किं? तसः बुद्धिगुहायाम् अन्तः सन्निविष्टः वर्तते। नित्यः स्फोटस्वरूपः शब्दः, नित्यः स्फोटरूपः शब्दः बुद्धिगुहायाम् अन्तः सन्निविष्टः वर्तते। बुद्धिगुहायाम् बुद्धिगुहा इत्यनेन तात्पर्यमिदमस्ति यत् हृत् पुंडरीकम्, अर्थात पुंडरीकम् इत्यनेन मांसगोलकं, हृद्देशे यत् मांसगोलकं विद्यते तस्मिन् मांसगोले यः तिष्ठति सः एव अन्तः सन्निविष्टः शब्दः हृत्पुण्डरीकमध्यस्थामिति कथितं वर्तते। एवं सति स्फोटरूपः यः शब्दः नित्यः शब्दः सः बुद्धिगुहायाम् अन्तः सन्निविष्टः अस्ति। अन्तः सन्निविष्टस्य शब्दस्य अभिव्यञ्जकः ध्वनिः। यदि ध्वनेः संसर्गः न भविष्यति तेन शब्देन सह तदा तस्य अभिव्यक्तिर्न भविष्यति, अथ च ध्वनौ अभिव्यञ्जकत्वमपि नागच्छति। यथा लोकव्यवहारे अस्माभिः दृश्यते यद् तमसि विद्यमानः घटः दीपकप्रकाशेन प्रकाशितः भवति, किन्तु यदि तमसा सह अंधकारेण सह प्रकाशस्य संसर्गः न भविष्यति, प्रकाशस्य संबन्धः न भविष्यति, तदा कथं तेन प्रकाशेन अंधकारावृतस्य घटस्य ज्ञानं भविष्यति, ज्ञानं भविष्यति अथवा तस्य घटस्य अभिव्यक्तिर्भविष्यति? न संभवति। एवमेव बुद्धिगुहायाम् अन्तः सन्निविष्टः यः शब्दः तस्य शब्दस्य तावद् न आवरणभङ्गः भवति यावद् ध्वनेः संसर्गः न भवति। अतः ध्वनेः असंसर्गे ज्ञान आवरणेन अज्ञान आवरणेन तिरोहितः, अज्ञान आवरणेन तिरोहितः। तो अज्ञान आवरणेन तिरोहितः यः शब्दः बुद्धिगुहायाम् अन्तः सन्निविष्टः सहि ध्वनिसंसर्गेण तस्य ज्ञानावरणस्य अभिभवः व्यक्तरूपः अर्थात श्रवण ज्ञान विषयः भवति। श्रवण ज्ञान अविषयः यः शब्दः श्रवण ज्ञान विषयः नास्ति, बुद्धिगुहायाम् अन्तः सन्निविष्टः वर्तते। विचारणीयः वर्तते यदि कश्चन जनः यदा स्वमनसि एव चिन्तयति यदि एवं स्यात् तदा सम्यक् भविष्यति। किं मनसा चिन्तितः यः शब्दः तद्शब्दजन्यं यद् ज्ञानं तेन ज्ञानेन अन्यः कश्चन ज्ञानवान् भवति न भवति। कारणमिदमेव
यद सह जनः तम शब्दं न श्रुतवान् येन शब्देन सह ज्ञानवान् भविष्यति, येन शब्देन तस्य ज्ञानं भविष्यति। अतः मनसा चिंतितः यह विषयः वर्तते तस्य विषयस्य ज्ञानम् अन्यस्य जनस्य जनान्तरस्य वा तदैव भवति यदा सः शब्देन अभिव्यक्तं करोति। एवं सति बुद्धिगुहायाम् अन्तः सन्निविष्टः यः शब्दः तस्य शब्दस्य आवरणभङ्गः ध्वनिना भवति। आवरणभङ्गः किमस्ति? तस्य व्यक्तरूपत्वम् आगच्छति तस्मिन् शब्दे, अर्थात् यः श्रवणज्ञानविषयः नास्ति सः श्रवणज्ञानविषयः भवति। एवमेव स्फोटग्रहणस्य ध्वनि अभिव्यक्तिरेकानुधायित्व दर्शनेन स्फोटज्ञानसामग्र्याः कश्चन ध्वनिकृतः संस्काररूपः उपकारः स्वीकर्तव्यः भवति। अस्य विषयः इत्थं ज्ञातव्यं यद् यथा लोके तमसि विद्यमानः घटः तदा एव ज्ञानविषयः भवति यदा प्रकाशः। तो सति प्रकाशे ज्ञानविषयः, प्रकाशाभावे ज्ञानाभावः। सति प्रकाशे घटः ज्ञानविषयः, सति प्रकाशाभावे घटः ज्ञानविषयाभावः। एवं सति अन्वय व्यतिरेकः वर्तते घट प्रकाशयोर्मध्ये। अन्वय व्यतिरेकाभ्याम इदं सिद्ध्यति यद प्रकाशः पूर्वतः विद्यमानस्य घटस्य व्यंजकः इति। एवमेव शब्दः अन्तः बुद्धिगुहायाम् अन्तः सन्निविष्टः वर्तते। ध्वनि संसर्गे सः श्रवण ज्ञान विषयः भवति, ध्वनि असंसर्गे सह श्रवण ज्ञान विषयः न भवति। ध्वनेः संबंधः यदा तेन सह भवति तदा सः शब्दः ज्ञान श्रवण ज्ञान विषयः। ध्वनेः असंसर्गे सति असंबंधे सति सः शब्दः ज्ञान विषयः न भवति इति अन्वय व्यतिरेकाभ्याम इदं सिद्ध्यति यद ध्वनिः शब्दस्य बुद्धिगुहायां प्रविष्टस्य शब्दस्य श्रवण ज्ञान योग्यं करोति, अर्थात श्रवण ज्ञान विषयतां संपादयति जनयति वा। एवं सति अत्र अन्वय व्यतिरेकाभ्यां ध्वनिः अन्वय व्यतिरेकाभ्यां ज्ञान साधनं यदिन्द्रियं विद्यते शब्द ज्ञान साधनं यदिन्द्रियं विद्यते श्रवणेन्द्रियमिति तस्यैव संस्कारः जातः। एवमपि लोके दृश्यते यद् कस्यचित् जनस्य ध्वनिः कस्यचित् जनस्य इन्द्रियं बहु सम्यक् वर्तते। इन्द्रियस्य सम्यक्त्वेपि प्रयाग क्षेत्रे प्रयाग नगरे उच्चरितः यः शब्दः किं सः शब्दः वयं शृणुमः या तं शब्दं वयं शृणुमः। केनचित् जनेन प्रयाग नगरे उच्चरितः यः शब्दः उच्चारितः शब्दः तं शब्दं वयं शृणुमः न शृणुमः। कारणं किमस्ति? कारणमिदमस्ति यद तस्मिन् शब्दे दूरत्वदोषः विद्यते। सः शब्दः दूरत्वदोषयुक्तः वर्तते। दूरत्वं व्याकरणे दूरत्वम् एकः दोष, दूरत्वं
एकः दोषः अस्ति। यथा साहित्यशास्त्रे अनेके दोषाः तद्वद् व्याकरणेऽपि केचन दोषाः भवन्ति। तेषु दोषेषु एकः दोषः दूरत्वमपि। अतः दूरत्व दोषयुक्तः यः शब्दः सः शब्दः ज्ञान विषयः न भवति। इंद्रियस्य सम्यगत्वेपि इंद्रियं सम्यग् अस्ति। इंद्रियस्य पार्श्वे श्रवण ज्ञान सामर्थ्यं विद्यते, श्रवण सामर्थ्यं विद्यते, किंतु इंद्रियस्य श्रवण सामर्थ्यस्य विद्यमानेपि यदि शब्दः दूरत्व दोष विशिष्टः तदा सः शब्दः श्रवणेन्द्रियेण ज्ञान विषयो न भवति। अतः विषयस्य संस्कारः कर्तव्यः, ज्ञान साधनस्य इंद्रियस्य संस्कारः न कर्तव्यः। एवं भवति यदि दर्पणं स्वच्छम् अस्ति, सम्यक् अस्ति, किंतु जनः लोचनाभ्यां विहीनः, तत्र दर्पणस्य न कश्चन दोषः। किंतु यः जनः लोचनाभ्यां विहीनः नास्ति, दर्पणमेव स्वच्छं नास्ति, मलिनत्व दोषयुक्तं वर्तते दर्पणं। दर्पणत्वे दर्पणं मलिनत्व दोष युक्तम अस्ति। तो मलिनत्व दोषेण युक्तं यद दर्पणं तेन दर्पणेन मुखस्य तादृशं प्रतिबिंबं नैव प्रतिबिंबयति यथा स्वच्छेन दर्पणेन भवति। अतः तत्र विषयः दर्पणस्यापि संस्कारः कर्तव्यः। एवमेव यतोहि तत्र दोषः विद्यते, मलिनत्व दोषः। एवमेव विषये शब्दे यदि दूरत्व दोषः विद्यते तदा सः दूरत्व रूपः दोषः परिहर्तव्यः। दूरत्व दोषे परिहर्ते एव शब्दस्य ज्ञानं भवितुं शक्नोति। अथ च कदाचिदेवमपि भवति यद् इंद्रियस्यापि माने तृतीयं मतं विद्यते यद् न हि मात्र स्वच्छेन दर्पणेन किमपि भवितुमर्हति, न हि वा केवलेन इंद्रियेण किंचित् भवितुमर्हति, इंद्रियमपि सम्यक् भवितव्यम्। अथ च तेन इंद्रियेण यस्य ज्ञानं भवति तदपि सम्यक् भवितव्यम्। एवं सति विषयस्य इंद्रियस्य उभयोः संस्कारः कर्तव्यः इति तृतीयं मतं विद्यते। अतः ध्वनेः अपि संस्कारः अथ च शब्दस्यापि संस्कारः। यदि मात्र ध्वनेः संस्कारः तदा ज्ञान साधनस्य संस्कारो जातः, या ध्वनिना यदि इंद्रियस्य संस्कारः तदा इंद्रियस्यैव। यदि केवलं शब्दस्य चेत् विषयस्य संस्कारः। इंद्रिय विषययोः उभयोः संस्कारः यदि ध्वनिना भवति चेत् उभयस्य या उभयोः संस्कारः सिद्ध्यति। अपरमपि एकं लक्षणं संस्कारस्य उक्तं यद् अतिशय विशेषः इत्यस्य इदमेव तात्पर्यं ज्ञातव्यं यद् यत् सामर्थ्यं तत्र नासीत् तत् सामर्थ्यस्य समुद्भावनमेव। अतः पूर्वं यानि लक्षणानि आगतानि संस्कारस्य तदेव सम्यक् प्रतिभान्ति इति मम मतं विद्यते। यद्
सामर्थ्योत्पादनमेव। प्रसुप्तायाः शक्तेः समुद्भावनं स्यात् अथवा शक्तेः आधानं स्यात् अथवा विषय इंद्रिययोः सानिध्यं वा स्यात्। एवं भूताः ये संस्काराः तेषां संस्काराणामेव ग्रहणं कर्तव्यम्। एवं रीत्या अस्मिन् पद्ये आचार्य भर्तृहरिः मतत्रयम् उपस्थापितवान्। इंद्रियस्य संस्कारः, विषयस्य संस्कारः, विषयेन्द्रिययोः उभयोः संस्कारः इति। तत्र किम बीजं यद् इंद्रियस्यैव संस्कारे, इंद्रियस्य संस्कारे किं बीजं, विषयस्य संस्कारे किं बीजं, उभयोः संस्कारे किं बीजं, किंच प्रमाणं, कश्च अनुभवः इत्यादि सर्वं व्याख्यानम् अग्रिमासु कारिकासु उपस्थापितं विद्यते। अद्य यद् व्याख्यानं कर्तव्यमासीत् कारिकाद्वयस्य तद् व्याख्यानं जातं। पुनः श्वः एतस्य विषयस्य उपस्थापनं भर्तृहरिदिशा यथामति करिष्यामि। तावत् भवतां समेषां श्रोतॄणाम् अहं हृदयेन स्वागतं करोमि, कार्तज्ञं बिभर्मि। अहं पश्यामि यद् प्रतिसप्ताहे शनिवासरे रविवासरे, प्रतिसप्ताहं शनिवासरे रविवासरे वा नूतनाः जनाः अत्र मां श्रोतुं संयुक्ताः भवन्ति। अहं भवतां समेषां नूतनानां श्रोतॄणां हृदयेन स्वागतम् अभिनन्दनं च करोमि। धन्यवादाः। नमो नमः। अत्रैव विरमामि। नमो नमः।